ओम ओम श्री गुरुभ्यो नमः। हरे ओम देवानान्नो व्यञ्जना प्रवोचाम विपन्यया उक्षेशो शस्यमाने यः पश्यादुत्तरे युगे ब्रह्माणस्पतिरेता शङ्करमारा इवाधमत देवानां पूर्व्ययुगे सा तस्य जायत देवानां युगे प्रथमे सा तस्य जायत तदाशा अन्वजायन्त तदुत्तानपादस्परे भोर्जज्ञोत्तानपादो भुव आशा अजायन्त अदितेर्दक्षो अजायत दक्षाद्दतेतिः परे अदेतिर्ह्यजानिष्ठितक्षया दोहिता तव तान् देवा अन्वजायन्त भद्रा अमृताबन्धवः यद्देवा अदस्सादले संरब्धा तिष्ठत अत्र वो नृत्यदामिव तीव्रो रेणुरपायित यद्देवायितायो यथा भुवनान्यपिन्वत अत्र समुद्र आगोह्लमासूर्यामदभर्तन अष्टौ पुत्रासो अदितेर्ये जातास्तन्वा अस्परे देवाङ्गुपप्रेत् सप्तभिः परामार्ताण्डमास्यत् सप्तभिः पुत्रैरदितरुपप्रेत् पूर्वं युगं प्रजायै मृत्यवेत् तत्पुनरमार्ताण्डमाभारत जनिष्ठा उग्रस्तः सेतुराया मन्द्रो ओजिष्ठो बहुलाभिमानः अवर्धन्निन्द्रं मरुतश्चिदत्र माता यद्वीरं दधनद्धनिष्ठा द्रोणशत्ता प्रश्नेचि देवैः पुरोषं सेन वा वृधुष्ट इन्द्रम् अभिवृते उतामाः पदेन ध्वान्तात् प्रापित्वा उदारन्तगर्भाः ऋष्वाते पादा प्रयज्जिगास्य वर्धन्वाजाौ ते तत्र त्वमिन्द्रशालावृकान् सहस्रमासन्दधिषे अश्विनावावृत्याः समनातो निरुपायासि यज्ञमाना सत्या सख्याया वक्षे वसाव्यामिन्दधारे सहस्राश्विना शूरदतुर्मघानि मन्दमानऋदादिप्रदाये सखेभिरिन्द्राय मन्दमानऋदादिप्रदाये सखेभिरिन्द्राय हिरेभिरर्थम् आभिर्यमायावपतस्युमागान्मिह प्रतम्रावपत्तमांसे सनामानाचिद्वसयोऽन्यस्मावाहन्निन्द्रा उषसो यथा नः ऋष्वैरागच्छत्सखेभिर्निकामैः साकं प्रातिष्ठा हृद्या जगन्थ त्वञ्जागन्थनमोचं मखस्युं दासं कृण्वानर्षाय विमायं त्वञ्चाकर्थमनावेस्योनान् पथो देवत्राञ्जासे विजानान् त्वमेतानि पप्रशे विनामेषान् इन्ददधिषेकभस्तौ नुत्ता देवाश्वासा वदन्त्युपरि बुध्नान् विनश्चकृत्थ चक्रैरस्याप्स्वानिषत्तमुतो तस्मै मद्भिच्चच्छद्यात् पृथिव्यामतेषतञ्जितो दप्पयोगोऽश्वदधा ओषाधीशो अश्वाद्यायति यद्वन्त्योजासो जातमुतमन्येनं मन्योरियाय हर्मेषु तस्थो इतः प्रतिज्ञ इन्द्रोऽस्य वेद वयस्सुपर्णा उपासे दुरिन्द्रं प्रियमे धरुषायो नाधामानाः अपध्वान्तमुवरुणे पूर्तिचक्षुर्मुग्ध्या अस्मान्निधये बद्धान् वसूनां वातर्कृषये क्षन्ध्या वा यज्ञैर्वा रोदस्योः अरवन्तो वायेरायवन्तः सातो वनुं वाद्ये सुषुणं सुष्टुतोधो हवा येषां सूरो नक्षत्रद्यां श्रावस्थिता मनसानं चक्षां चक्षाणायत्रा सुविताय देवाद्यौर्णवारेऽभिकृणवन्तस्वैः यमेषामृतानाङ्गे सर्वता ताये कृपणन्तरत्नं धियञ्च यज्ञञ्च साधन्तस्तेनो धान्तो असव्या अमसामि आतत्ता इन्द्रायवः पणन्ताभय ऊर्वं गोमन्तन्तीर्थान् चकृत्स्वा अन्ये पूर्वपुत्रां महीं सहस्रधारां रहतीन्दुक्षन् श्रुतीवैन्द्रं वासे गृणध्वमनार्थं दमयन्तं प्रतन्योन् रुक्षणं भगवान् सुभक्तिं भर्तायो वज्जन्नर्यं पुरुक्षो यद्वावाना पुरतमं पुराशालावृत्रहेन्द्रो नामान्यप्राह अचेति प्रासहस्पतिस्तु विष्मान्निदे मुष्मचकृत्ता वेकरत्तत् प्रसवा आपो महिमानामत्वं कारुर्वोचाचिदाने विवस्वातः प्रसप्तत्रेधा हि चक्रमुः प्रसत्वारेणामतिसिन्धुरोजसा पतेर्दद्वरुणो जाता वे पथः सिन्धो यद्वाजाङ्गभ्यद्रावस्त्वं भूम्याधिप्रवताय सानूनाय देशामग्रञ्जगातामिरज्यसे दिविस्वनो जातते भूम्योपर्याणन्तं शुष्ममुदीर्ति भानुना अभ्रादिव प्रस्थानयन्ति वृष्टयः सिन्धुर्यदेति वृषभो नरोरुवत् अभित्वा सिन्धो श्रीमिन्नमातरो वा श्रार्षन्ति पयासैव धेनवः राधे अव्युद्ध्वानयसि त्वमित्सितो इदा सामग्रं पर्वतामि नक्षसि इमं मे गङ्गे यमुने सरस्वति श्रुतिदृस्तोमं धचता परुष्ण्या सिक्त्यामारुद्धिजैवितस्यार्जीकीये शृणुह्या सुषोमाया सितासीते सरिते यत्र सङ्गथे तत्र प्लुता स्वादिममुत्पातन्ति ये वै तन्वा अंविसर्जन्ति धीरास्ते जनाः स्वप्रदत्तं भाजन्ते तिष्ठामया प्रथमय्याता वेसजो सुसर्त्वा श्वेत्यात्या त्वं सिन्धोकुभया गोमतीं कृं मे हत्वा सरसंयाभिरीयासे हृतीत्ये नीरुषाते महित्वा परिजर्यां सुभरते रजांसि अथ सिन्धोरपसापस्तमाश्वानचित्रावोषे विदर्शता
स्वश्वा सिन्धुस्वरथा सुवासा हिरण्ये सुकृता वाजनेवते ऊर्णावते युवते शीलमावत्युधादिवस्ते स्वभगा मधुव्रतं सुखं प्रसंयोजे सिन्धोर्षिणं तेन वातं सनिषदस्मिन्नाजौ महान्यस्य महिमापानस्य ते दब्धस्य स्व्याशसो ऋषादास विरप्शिनः आवारञ्जस ऊर्जा महान्यस्य महिमापानस्य ते दब्धस्य स्वयाशसो विरप्शिनः महान्यस्य महिमापानस्य ते दब्धस्य स्वयाशसो विरप्शिनः आवारञ्जस ऊर्जां विष्टिष्विन्द्रं मरुतो रोदासी अनक्तनः उभयथानो हानि स चाभुवासतस्तुतो वरिवस्याता उद्भिदाः तदुश्रेष्ठं स्वानं सुनोतनात्यो न हस्तायतो अदृशोतरे विदध्या अर्याभिभोधिपौंस्यं महोराय चित्तरुते दर्वातः तदिध्यस्य स्वारं विवेरपोयथा पुरामना वेगातुमश्रेत् गोरणजित्वाष्ट्रयाश्वादिप्रेमध्वरेष्वध्वराङ्गाश्रयोः अपाहतरक्षसो भङ्गुरावातस्कभायतनिरतिं चेदतामातिं स्कभायतनिरतिं चेदतामातिं आनोर्यं सर्वावीरं सुनोतनदेवाव्यं भरतश्लोकामद्र्यः दिवश्चिदा वोमावत्तरेभ्यो विभ्रनादाश्वापस्तरेभ्यः वायोश्चिदा सोमारभस्तरेभ्योऽग्नेश्चिदर्चविचुकृत्तारेभ्यः भुरन्तो नो यशसोत्तन्धासो ग्रावाणो वाचा दिविता नरोयित्राधोते काम्यं मध्वा घोषयन्तो अभितो पितस्तुराः शृण्वन्ति सोमचरासोद्रायो निरस्य रसं कविशो ध्वन्ति ते ध्वन्त्युधारुपसहितानायकन्नरो हव्यानमर्जयन्तासभिः एतेनारस्वपासो भूतन् य इन्द्राय सुनुथ सोमामद्दर्यः वामं वामं वो दिव्यायुधां नेवसु वसुवः पार्थिवाय शृण्वते अभ्रपुषोणवाचा पुरुषा वसु अभिष्मन्तो न यज्ञावीजानुषाः सुमारो तन्न ब्रह्माणामर्हसे गणमस्तोष्येषान्न शोभसे श्रियेमर्यासो अञ्जीङ्ग्राकण्वत् सुमारो तन्न पूर्वेरतिक्षपाः दिवस्पुत्रास एतान येद्रादित्यासस्ते अक्राणवा वृधो प्रये दिवः पृथिव्यानबर्हणात्मना ऋचिरे अभ्रान्न सूर्याः पाजस्वन्तो न वीराप्मानस्य वो ऋषादा सोनमर्या अभिद्यावः युष्माकं बुध्ने ये दिवस्पुत्रास एतान येद्रादित्यासस्ते अक्राणवा वृधो प्रये दिवः पृथिव्यानबर्हणात्मना ऋचिरे अभ्रान्न सूर्याः पादस्सन्तो न वीराप्मानस्य वो ऋषादा सोनमर्या अभिद्यावः युष्माकं बुध्ने अपान्नयामानि विधुर्यति न महिश्राथर्यते विश्वप्सुर्यज्ञो अर्वागेयं स्वप्रेस्वन्तो न सत्राच आगात यूयन्धोषु प्रेजोनश्मिभिर्ज्योतिष्मन्तो न भासा विष्टिशो शेनासो न स्वयर्षसो ऋषादातः प्रवासो न प्रतिदातः परिपुरुषाः प्रियध्वद्वेमृतः पराकाद्योऽयं संव्राणस्य वस्वाः विदानासो स्वराज्यस्याराचिद्वेषसनतर्यो योत य उदति यज्ञाद्धरेष्ठा मृद्भ्यो न मानुषो ददार्थ रेवत्सवयो दशरे सुवीरं च देवानामपि गोपीथे अस्तु ते हि यज्ञेशो यज्ञा सोमा आदित्येन्द्रनां नाशम्भाविष्ठाः तेनो अवन्तरचतुर्मनीषां महस्यामन्नध्वरे च कानाः विप्रा सोनमन्नाभिस्वाद्यो देवाव्यो ओन यज्ञे स्वप्नतः राजानोणचित्रासु सन्दृशाः क्षतेनान्नमर्या रेपसाः अग्निर्णये भ्राजसा रुक्मवक्षतो वातासो न स्वयुजः ऊतयः प्रज्ञाता रोणज्येष्ठाः सुनीतियस्तु शर्मा नोणसोमा रतयिते रथानान्नये एरासनाभ्योजगीव वाता सोनयेधुना योजगत्नवोऽग्नीनान्न जिह्वावीरोकिणाः वर्मण्वन्तो न योधाश्मेवन्तः पितॄणां शंसाः सुरातयाः वर्मन् रथानान्नये एरासनाभ्योजगीवां सोनुशूरा अभिद्यावः प्रेयवो नमर्या घृतपुरुषोऽभिस्वर्तारो अर्कन्नसुष्टुभः अश्वा सोनये ज्येष्ठा आशवो दिदिशवो नरत्यसुदानाभः आपो न निम्ने ऋधुभृतिगत्नवोऽग्नीनान्न जिह्वावीरोकिणाः ग्रावानोणसूर्यसिन्धु आपोणनिर्भृतिगत्वो विश्वरूपाङ्गीरसो न सामाभिः ग्रावानोणसूर्यसिन्धु मातरादधिरासो अद्रायो न विश्वः शिशोलानक्रीड्यस्तु मातरो महाग्रामो न यामन्नृतत्विषा उषसान्नकेतवोद्धर्ष्येष्भय्यवोनाञ्जिभिर्विश्वतन्न सिन्धावो न यय्यो भ्राजातष्ट्यः परावतो न योदानानि मुमिरे सुभागान्नो देवाः कृणता सुरत्ना हिरण्ये सुकृता वाजिनीवति सुभागान्नो देवाः कृणुता सुरत्नान् अस्मान् स्तोत्रमारतो वावृधानाः अधिस्तोत्रस्य सख्यस्य गातृष्णाद्योऽर्थधेयानि सन्ति
अपश्यमस्य महतो मायित्वमर्त्यस्य मर्त्यास विक्षो नानाहनो विभ्रते सम्भारेते असिन्वति बप्साते भूर्यतः गुहाशिरोणीतमृथा कक्षे असिन्वन्नचिह्वयावनानि अत्राण्यस्मै पद्भिः सम्भारन्त्युत्तानहस्तानमसाधे विक्षो प्रमातुः प्रातरङ्गुह्यामिच्छन् कोमारोणवीरः सर्पदुर्वेः सन्नपक्वमा विदुच्युषन्तं बृह्वांसं रिपोपस्थे अन्तः तद्वां प्रतम्बरोदते प्रब्राव्यमिदायमानो मातरागर्भोत्ते नाहं देवस्य मर्त्यच्युकेताग्निरङ्गविचेता सप्रचेता योऽस्मान्नन्तर्श्वा आदधात्याज्यैर्घृतेर्जुहोति पुष्याते तस्मै सहस्रामक्षिभिर्विचक्षेऽग्ने विश्रुतः प्रत्यङ्गाचित्तं किं देवेषु येन चकृर्थाग्ने पृच्छामि नृत्ताम विद्वान् अक्रीडन् क्रीडन् हरिरत्ता वेदन् विपर्यवश्चाकृतगामी वासिः पिशोचोऽश्वान् युजैव नेचारजीतिभिर्शनाभिर्गृहीतान् जीतिभिर्शनाभिर्गृहीतान् चक्षुदे मित्रोऽवसोऽभिस्जातुः सरस्वती तामकवन्नभिष्णुक चक्षुदे मित्रोऽवसोऽभिस्जातस्समार्धे पर्वाभिर्वावृधानः अग्निसप्तिं वाजं भरन् ददात्यग्निर्वीरं श्रुत्यं कर्मनिष्ठाम् अग्निरोदासी विचारत्समञ्जन् अग्निर्नारीं वीरकुक्षिं पुरन्धिम् अग्निरप्नाथः समेतस्तु भद्राग्निर्महेरोदासी आविवेश अग्निरेकञ्चोदयत्समस्वग्निर्वृत्राणि दैत्रे पुरोणे अग्निर्हत्यञ्चरातः कर्णामावाग्निरद्भ्योन्द्राधज्जरोथम् अग्निरत्रिं घर्मोर्षदन्तरग्निर्मेधं प्रतियास्यत्सम् अग्निर्दाद्रवेणं वीरपेशा अग्निर्श्रियसहस्रासनोते अग्निर्द्विहव्यमाततानाग्नेर्धामानि बिभ्रता पुरुत्रा अग्निमुक्तैरुषा यो विह्वायन्ते अग्निन्नरो यामानि बाधिता सह अग्निं वयो अन्तरिक्षे पतन्तोऽग्निसहस्रापरि गोनाम् अग्निं विषा ईळते मानुषीर्या अग्निं मनुषो नहोषो विजाताः अग्निर्गान्धर्वीं पथ्यां प्रतस्याग्नेर्गव्योतिर्घृतान् शत्ता अग्नये ब्रह्मार्भुवत्सुतक्षुरग्निं महामावोचा मातुरुक्तिम् अग्ने प्रावदरितारयीयविष्ठाग्नें हैद्रवेण मायाजस्व एमा विश्वाभुवनार्जुह्वदशिर्होतान्यसीद् अभुवनानि जुह्वदर्शिर्होतान्यसीदत्पितानाः स आशिषा द्रवेणमिच्छमानः प्रथमच्छदवराङ् आविवेश स आशिषा द्रवेणमिच्छमानः प्रथमच्छदवराङ् आविवेश किं स्वीदासीदधिष्ठानमारम्भाणं कथमच्छित्कथासीत् यतो भूमिं जनयन् विश्वकर्मा विद्यामोरुणोन्महिना विश्वचक्षाः विश्वतश्चक्षुरत विश्वतो मुखो विश्वतो बाहुरत विश्वतस्पात् सम्बाहुभ्यां धमा सम्पतत्रेर्द्या वा भूमिः जनयन् देवेकाः किं स्विद्वनङ्कौथ वृक्षासहितोऽद्या वा पृथिवी निष्ठचक्षुः मनीष न मनसा पृच्छते दुतद्युतद्भुवनानि धारयन् मनीष न मनसा पृच्छते दुतद्यदद्यतिष्ठद्भुवनानि धारयन् याते धामानि परमाणि या मध्यमा विश्वकर्मन्नुते मा शिक्षासिभ्यो हविषस्वदाव स्वय्याजस्व तन्नं वृधानः विश्वाकर्मन् हविषा वावृधानः स्वय्याजस्व पृथिवीमुतद्यां मुह्यन्त्वन्याभितोदनास्यः अस्माकं मघवा सूर्यस्तु वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम देहुवेम सनो विश्वानि हवनानि जोषद्विश्वशं भूर्वसे साधुकर्म चक्षुषः पितामना साहिधीरो घृतमेन यदन्नं नामाने यदेदन्तादादृहन्त पूर्व आदिद्या वा पृथिवी प्रथेतां विश्वकर्मा विमाना आद्विहाया धाता विधाता पारमोदसन्दृग तेषामिष्टानि समिषामादन्ति यत्र सप्तऋषीन् भर एकामाहो यो नः पिता जनिता विधाता धामान् वेदभुवनानि विश्वा यो देवानान्नामधा एका एवं सम्पष्टं भुवनायन्तिन्या तायाचिन्तद्रवेणं समस्मार्षायः पूर्वे दरितारोणभूनाम् असूर्ते रजासिंशत्ये ये भूतानि समकृण्वन्निमाने परो दिवा पर एना पृथिव्या परो देवेभिरसूरैर्दस्ते कं स्विद्गर्भं सूरैर्दस्ते कं स्विद्गर्भं प्रथमं दध्रापो यत्र देवाः समपश्यन्त विश्वे तमिद्गर्भं प्रथमं दध्रापो यत्र देवाः समगच्छन्त विश्वे अजस्यना भावध्येकमर्पेतं यस्मिन् विश्वानि भुवनानि तस्थो न तं वीदाथय इमा जिदानान्यद्युष्माकमन्तारं बभूव नीहारेण प्रावृता तल्प्या चासुतर्वा उक्तशासश्चरन्ति
यस्ते मन्यो वेदध्वज्रताय कथ ओजः पुष्यति विश्वामानुषक स ओजः पुष्यति विश्वामानुषक साह्यामदा समार्यन्त्वया युजा सहस्कृतेन सह सा सहस्रुता मन्युरिन्द्रो मन्युरेव सा देवो मन्युर्होता वरुणो जातवेदाः मन्युं ईळते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभिमन्यो तपसस्तवीयान् तपसा युजा विजाशत्रून् अमित्रः वृत्रः दस्योः त विश्वावसोऽन्याभरात्वन्नाः तम्हिमन्योऽभिभूत्योजा स्वयम्भूर्भामो अभिमातिशाः विश्वचर्षणिस्तहोर्सः वानस्मात् स्वोजः प्रतानाचितेः अभागसन्नपरे तोऽस्पितवक्रत्वा विषस्य प्रतेतः अयन्ते अस्पिपुमे तन्त्वामन्यो क्रतुर्जेहेळाहं स्वातनोर्बालदेयाय मेः अयन्ते अस्मिमे हिर्वाङ् प्रातेतेन साहुरे विश्वधायः मन्यो वज्रन्नभिमामा वा वर्स्महना वतस्यो कृतबोध्यापेः विप्रे दक्षिणतो भवामेधा वृत्तानि जङ्घना उभूरे ज्योमे तैधरणं मध्वोग्रम् उभा ऊपां शुप्रथमापि भाव स्वया मन्यो सरथामावजन्तो हर्षामाना स्वधृषितामारुतः तिग्मेषा व आयुधा संमिषानाभिप्रयन्तु नरो अग्निरूपाः अग्निरेव मन्योत्विषतस्य हस्तसेनानीर्णसहुरे हूतेधि हत्वा शत्रून्विभाजस्वेद ओजोमिमानो विमृतो नृतस्व स्वसुमन्योऽभिमातिमुस्मे ऋतुन् मृणन् प्रामृणन् प्रेषत्रून् उग्रन्ते पाजो नन्वारो रुद्रे वशे विशन्नैसेकदत्तम् एको बहुनामाचमन्यवेदो विषं युधे संशेषाधि अकृतरुक्वया युजा वयन्जुमन्तं घोषं विजयाया कृण्महे विजयशकृतीन्द्रायवानवब्रवो ओस्माकं मन्योऽधिपा भावेह प्रियन्ते नामा सहुरे गृणीमसि विद्मातमुत्संहिता भूता आभूत्याथ जावज्जसायकथो विवर्षविभूत उत्तारं तन्त्वा कृत्वा नो मन्योथा मेद्येधिमाधनस्य पुरोहोत संसृति संसृष्टन्धनामुभयं समाकृतमस्तभ्यं दत्तां वरुणश्च मन्योः भियन्दधाना हृदये श्रुत्रापराजितासोपनिलायन्तां सत्येनोत्तापिता भूमिः सूर्येणोत्तापिता द्यौः ऋतेनादित्यास्तिष्ठन्ति दिविसमोधिष्ठितः सोमेनादित्या बलेन सोमेन पृथिवीं हेम अथो नक्षत्राणामेषामुपस्थे सोमाहीतः सोमं मन्यते पपिवान् यत्संपिंशन्त्योषाधिं यत्संपिंशन्त्योषाधिं सोमय्यं ब्रह्मणो विदुरणतस्याश्नाति कश्चन आच्छद्विधानैर्गुपितो बार्हतैः सोमरक्षितः ग्रावणामिच्छृण्वन्तिष्ठसि न ते अश्नाति पार्थिवः यत्त्वा देवप्रविबन्धिताप्यायसे पुनः वायुः सोमस्य रक्षिता समानाम्मास आकृतिः रयिभ्यः सीदनुदेयेनाराशंसेन्योचानि सूर्याया भद्रमिद्वा सौगाथायैति परिष्कृतं चित्तीरा उपबृहाणं चक्षुरा अभ्यञ्जानं द्यौर्भूमिः कोशा आसीत् द्वितीयात् सूर्यापतिं स्तोमासन् प्रथितेः कुरीर्छन्दा ओपुषः सूर्याया अश्विना वराग्निरासीत् पुरोक्वः सोमो वधूयुरा भुवदश्विनास्तामुभावरा सूर्यान् यत्पत्येषं सन्ति मनसा सविता ददात् मनोऽस्य न आसीत् द्यौरासीत् दूतच्छतिः शुक्रावनड्वाः आवास्तान् यदयात् सूर्याग्रहं ऋक्सामाभ्यामभिहितौ गावो तेषां मनावीतः श्रोत्रन्ते चक्रे आस्तान् द्विपन्थाश्चराचरः शुचि ते चक्रे यात्याव्यानोक्ष आहतः अनो मनस्मयं सूर्यारोहत्प्रीतेपतिम् सूर्याया वहतुः प्रागात् सवितायमवासृजित अघासो हन्यन्ते गावोर्जुन्योः पर्युह्यते यदश्विना पृच्छमानाव्यातं चक्रेण वहतुं सूर्यायाः विश्वे देवा अणुतद्वामजानन् पुत्रः पितरा वरुणीति पूषा यदयातं बृहस्पतिवरेयं सूर्यामुपा क्वैकं चक्रं वामासीत् क्व देष्ट्राय तस्थतुः द्वेते चक्रे सूर्ये ब्रह्माणा ऋतुधा वेदो अथैकं चक्रं यद्गुहात् तद्धातयेद्वेदो सूर्यायै देवेभ्यो मित्राय वरुणाय च ये भूतस्य प्रचेतस इदन्तेभ्यो कृण्णमः पूर्वापरञ्चारतो माययैतौ शिशो क्रीडन्तौ परियातोद्धरम् विश्वान्यन्यो भवानाभिशिष्टारतोऽङ्गण्यो विदधज्जायते पुनः नवो भवति जायमानोऽह्नाङ्केतुर्षसामेत्यग्रं भागं देवेभ्यो विदधात्यायं चन्द्रमास्तिरते दीर्घमायोः सुखिं शुकं शल्मलं विश्वरूपं हिरण्यवर्णं सुपतं शुक्रम् आरोह सूर्य अमृतस्य लोकं स्योनं पत्ये वहतुं कृणुष्व उदीर्ष्वातः पतेवती एषा विश्वावासुर्नमासा गीर्भिरेळे अन्यामिच्छाप्यदश्रुतं व्यक्तां स्ते भागो जनुषा तस्या विद्धि
उदीर्ष्वातो विश्वावसो नमासेळामहे त्वा अन्यामिच्छ प्रभर्व्या संजायां पत्याः अक्षरादिवसन्तु पन्थायै भिस्सकायो यन्ति नोऽव्रेयं समर्यमासं भगो नोनिनीयात् सञ्जास्पत्यं स्वयमामस्तु देवाः प्रत्वा मुञ्चामि विरोणस्य पाशाद्येन ताबध्नात् प्रत्वा मुञ्चामि विरोणस्य पाशाद्येन ताबध्नात् सविता सुषेवाः ऋतस्य योनौ सुकृतस्य लोकेरिष्टान्त्वा सहपत्या दधामि प्रेतो मुञ्चामि नामतस्तु बद्धामुपतस्करम् यथेयमिन्द्रमेढ्यस्तु सुपुत्रा सुभगा साति पूषात् प्रेतो नायतो हस्तकृह्याश्विनात् त्वा प्रवाहतामृतेन घ्रान् गच्छ गृहपत्नी यथा सोऽवशनी त्वं समावदासि यः प्रियं प्रतया ते समर्थितामस्मिन् गृहे कारपत्या यदा गृहे येनापत्या तन्वा संसृजस्वाधाजिव्रिये विदथमावदाथः नीललोहितं भावति कृत्या शक्तिर्विज्यते एधन्ते अस्या ज्ञातैः पतिर्बन्धेषोपज्यते परादेशा मूल्यं ब्रह्मभ्यो विभादावसो कृत्येषा पद्वते भूत्वा दाया वीडते पतिम् अश्रीरातनोर्भावतिर्षाति पापयामया पतिर्यद्वध्वो ओ वासा सा स्वङ्गामभिदित्सा ते एवद्भश्चन्द्रं वाहतुं यक्ष्मायन्ति जनादनो पुनस्तान्यज्ञा देवानेन्दुयत आगताः मा वेदन् परिपन्थिनो या आसीदन्ति तं पाति स्वकेभिर्दुर्गमति रामभद्रान्त्वरातयः सुमङ्गलेरियं मधुवतिमां समेत पश्यात सौभाग्यमस्यै दत्त्वा याथास्तं विपरेतन तिष्ठमेतत्प्रटोकमेततापाष्टवद्विषवन्नैर्दत्तावे द्विषवन्नैर्दत्तावे सूर्यायो ब्रह्मा विद्यात्सैद्वाधूयमर्हति आषसानं विषसानमथो अधिकृतानं सूर्यायाः पश्यरूपाणि तानि ब्रह्मा तुषन्धति गृह्णामि ते सौभगत्वा यहस्तं मयापत्या जरदष्टिर्यथा साः भगोर्यमासा पिता पुरन्धर्मह्यं त्वा दुर्गार्हापत्याय देवाः तां पूर्णञ्छिवता मामेराय स्वयस्यां बीजं मनुष्या आवपन्ति याना ऊरुषते विषया ते यस्यां शन्तुः प्रहरामशेपं तुभ्यमग्रे पर्यावहन् सूर्यां वाहतुनाथः पुनः पतिभ्यो जायान्दा अग्ने प्रतया सह पुनः पत्नीमग्रदायुषा सह वर्चसा दीर्घायोरस्य यफतिर्देवाधिर्दशतं सोमः प्रथमोऽव्यविदे गन्धर्वोऽव्यविद उत्तारः तृतीयो अग्निष्टे पतिस्तुरीयस्ते मनुष्यजाः सोमो दद्गन्धर्वाय गन्धर्वोदादत्ये रीञ्चा पुत्रांश्च गन्धर्वोदादत्ये रीञ्चा पुत्रांश्चादादगिर्मह्यमुथो इमां यैव स्तम्माव्योष्टं विश्वमार्विश्रुतं क्रीडन्तौ पुत्रैर्नत्रभिर्मोदमानो स्वे गृहे आनुः प्रताञ्जानेतु प्रतापादराधरसायसमानत्वरिमा अदुर्मङ्गलैः शन्नो भवद्युपदेशं चतुष्पदे घोरचक्षुर्बाधिग्देवापशुभ्यः सुमनः सुवर्चाः वीरसोर्देवकामस्यो न शन्नो भवद्युपदे वीरसोर्देवकामास्यो न शन्नो भवद्युपदेशं चतुष्पदे इमान्तुमिन्वेढ्यः सुपुत्रां सुभगाङ्कृणो शास्यां पुत्राणाधे पतिमेकादशं कृधे सम्राज्ञेश्वरे उपसम्राज्ञेश्वश्रुवां भव नरान्दरि सम्राज्ञे उपसम्राज्ञे अधिदेवशो समञ्जन्तु विश्वे देवास्तमापहृदाय नरौ सम्मातरिश्वासिन्धादा समुदेष्ट्रिये दधातनौ अविधवा भववर्षाणि संसाग्रन् सुव्रता तेजस्वी तेजस्वी च धर्मपत्नी पतिव्रता जनेद्भ्यो पुत्राणि मा चतुःकल्लभे क्वाचित् भर्ता ते सोमपाणित्यं भवेत् धर्मपरायणः अष्टपुत्रा भवत्वञ्च सुभगा च पतिव्रता भर्तुश्चैव पितुर्भ्रातुर्हृदयानन्दिनी सदा इन्द्रस्य तु यथेन्द्राणि श्रीधरस्य यथा श्रिया शङ्करस्य यथा गौरी तद्भर्तोरविभर्तारि अत्र ये रथानो सूया स्याद्विशिष्टस्याप्यरुन्धाति कौशिकस्य यथा चिते तथा त्वां विभर्तारि ध्रुवै दिपोष्यामय मह्यं त्वादात् बृहस्पतेः मयापत्या प्रदावाति सञ्जये शरदशतं भीसोतोरसक्षत हरिः ओम्।